चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेशस्वभावानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तदा जय जयारावो रसपुष्टिरलौकिके चूर्णप्रसूनवृष्टिश्च मुहुःशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः सठा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चिच्चित्तस्य शोधाय कलहु पवित्रम् अघोघविध्वंसकरं तथैव कथासमानं भुवि नास्ति चान्यत् के के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमाराऊचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकास्तृणः कुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूरः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपृष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वमभूत्पत्तनमुत्तमम् यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः स्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुचल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामास्तयोरासन्न सुखाय गृहादिकम् पश्चाद्धर्माः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतस्तदा धनार्थं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो मृषम् एकदा सद्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडाङ्गं समुपेहिवान् पीत्वा जलं निषण्णस्तु प्रजादुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसे
वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम्। ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितम्। मदीयाः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते। मद्दत्तं नैव गृह्णन्ति प्रीत्या देवाद्विजादयः। प्रजादुःखेन शून्योऽहं प्राणांस्त्यक्तो मिहागतः। दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना। दिग्धनं चानपत्यस्य दिक्कूलं सन्ततिं विना। पाल्यते या मया धेनुः सा बन्ध्या सर्वथा भवेत्। यो मया रोपितो वृक्षस्थोऽपि वन्द्यत्वमाश्रयेत्। यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति। निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे। इत्युक्त्वा च रुरोदोच्चैस्तत्पार्श्वं दुःखपीडितः। तदा तस्य यतेश्चित्ते करुणाद्भूद्गरीयसी। तद्भालाक्षरमालां च वाचयामाश योगवान्। सर्वं ज्ञात्वा यतिः पश्चाद्विप्रमुचे सविस्तरम्। यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः। विवेकं तु समासाद्य त्यज संसारवासनम्। शृणु विप्र मया तेद्य प्रारब्धं तु विलोकितम्। सप्तजन्मावधि तव पुत्रो नैव च नैव च। सन्ततेः सगरो दुःखमवापाङ्ग पुरा तथा। रेमुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखम्। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि। नो चेत्यज्याम्यहं प्राणांस्त्वदग्रे शोकमूर्च्छितः। पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव च। गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः। इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः। चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात्। न यास्यसि सुखं पुत्राद्यथा दैवहतोद्यमः। अतो हठेन युक्तोऽसि यर्थेनं किं वदाम्यहम्। तस्याग्रहं समालोक्य फलमेकं स दत्तवान्। इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति। सत्यं शौचं दयादानमेकभक्तं तु भोजनम्। वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः। एवमुक्त्वा ययौ योगे विप्रस्तु गृहमागतः। पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित्। तरुणी कुटिला तस्य सख्यग्रे च रुरोदः। अहो चिन्ता ममोत्पन्न फलं चाहं न भक्षये। फलभक्षेण गर्भः स्यात् गर्भेणोदरवृद्धिता। स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत्। देवाद्धाटी व्रजेद्ग्रामे पलायेद्गर्भिणी कथम्। शुकवह्नि वसेद्गर्भस्थं कुक्षेः कथमुत्सृजेत्। तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत्। प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे। मन्दायां मयि सर्वस्वं न नान्दा संहरेत्तदा। सत्यशौचादिनियमो दुराराध्यः सदृश्यते। लालने पालने दुःखं प्रसूतायाश्च वर्तते। वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं। पत्या पृष्टं फलं भुक्तं भुक्तं चेति तयेरितम्। एकदा भगिनी तस्यास्तद्गृहं स्वेच्छया गता। तदग्रे कथितं सर्वं चिन्तयं वहति मे। दुर्बला तेन दुःखेन ह्यनुजे करवाणि किम्। साब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः। तावत्कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखम्। वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकम्। षाण्मासिको मृतो बाल इति लोको वदिष्यति। तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे। फलमर्पयधेन्वै त्वं परीक्षार्थं तु साम्प्रतम्। तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः। अथ कालेन सा नारी प्रसूता बालकं तदा।
आनीय जनको बालं रहस्ये धुन्धुलिं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नमात्मदेव प्रचोदयात् ददौ दानं द्विजातेभ्यो जातकर्म विधाय च गीतवादित्रघोषो भूत्तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ते कुचे मम अन्यस्तन्ये निर्दुग्धः कथं पुष्पाणि बालकं मत्स्वसूश्च प्रसूताय मृतो बालस्तु वर्तते तामाकार्य गृहे रक्षसातेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं 3 मासे निर्गते चाथ साधेनु सुसुविर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिद्रक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धेन्वा बालः प्रसूतस्तु देवरूपेति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तु सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनया बुभौ गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षे क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनम् चौरः सर्वजनद्वेषी परवेस्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तस्वसङ्गतः तेन वेश्याकुसङ्गेन पित्र्यं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः वन्द्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणं त्यज्यामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशं न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीवनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः प्रेताब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्कुरहं शठः कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहे स्थिमांसरुधिरे भिमतिं त्यजत्वं झायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमासु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम् एवं सुतोक्तिवसतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनीयतं दशमस्य पाठात्। जय जय श्रीपद्मपुराणे उत्तरेखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।